अखिल जगन्मातरम् अस्मन्मातरम् अशरण्यशरण्या अनन्यशरणः शरणमहं प्रपद्ये वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्याम् अभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिर्युक्तां सदा सिद्धिभिः सरसिजनयने सरोजहस्ते धवलधरां सुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद मह्यं प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम् वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वधां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीम् अदितिं चरितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां चाक्षीं क्रोधसम्भवां अनुग्रहपरां बुद्धिं अनघां हरिवल्लभां अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरम् पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां इन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करणीं शान्तां शुक्लमाल्यां परां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धरामुदारान्तां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रैणसौम्यां शुभप्रदां नृपमेष्मगदानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनिताल्लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलाजताक्षीं श्रीविष्णुहत्कमलवासिनि विश्वमातः क्षीरोदये कमलकोमलगर्भगौरीं लक्ष्मीप्रसीद सततं नमतां शरण्ये हरिः ॐ शुक्लां वरदरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य विरदवक्त्राद्याः पारिषद्याः परश्चतुं
विघ्नं विघ्नन्ति सततं विश्वक्सेनं तमाश्रये व्यासं वसिष्ठं शक्ते पौत्रमकल्पशो पराशरात्मजं वन्दे सुखदातं तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वतः युधिष्ठिरश्चान्तनवं पुनरेवाभ्यभाषत युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं सुवन्तकं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किञ्जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्मोवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायस्तुवन्नमस्यं च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेर्नरः सदा परमय्यो महत्तेजः परमय्यो महत्तवः परमय्यो महद्ब्रह्मा परमय्यः परायणम् पवित्राणां पवित्रय्यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानां योग्यः पितः यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति न एव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं ये शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतले ऋषिर्नाम्नां सहस्रस्य वेदौ जातो महामुनिः छन्दोनुष्टप्तधा देवो भगवान् देवकीसुतः अमृतामूद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य श्रीवेदौ यातो भगवान् ऋषिः अनुष्ठुप्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतां सोद्भवो भानुमतिबीजो देवकीनन्दनस्पृश्चेति शक्तिः उद्भवक्षोभनो देव इति परमो मन्त्रः शङ्खवृन्नन्दगीचक्रीति कीलको शाङ्गधन्वागदाधर इत्यस्त्रौ रथाङ्गवाणिरक्षोभ्य इति नेत्रौ त्रिसामासामगः सामेति कवचो आनन्दं परब्रह्मेति योनिः ऋतुः स्वदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामस्तोत्रपारायणे विनियोगः ध्यानम् क्षीरोदन्वत्प्रदेशे श्रुतिमणिविलसत्सैकतेर्मौक्तिकानां मालागुप्ताधरस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरिविरचितैर्मुक्तबीजूषवर्षैः आनन्देन पुनीया हरिणनिरगदा शङ्खपाणिर्मुकुन्दः भूपादो यस्य नाभिर्वियलसुरनिलश्चन्द्रसूर्यो च नेत्रे कर्णावासाशिरोद्योर्मुखमभिलहनो यस्य वास्तेजमब्धिः
तस्तं यस्य विश्वं सुरनरकगो भोगिगन्धर्वदेत्रे चित्रं रं यदेदं त्रिभुवनवपुषं विष्णुमेशं नमामि कान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणो सहायवक्त्यस्थलतोऽभिगौस्तुभं नमामि विष्णुं सरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आजीनमम्बुदस्याममायताक्षरमकृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षतं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये हरिः ओम् विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविधां नेता प्रधानपुरुषेश्वरः नारसिंहबभुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्तानुर्भूतादिर्नतिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभो शम्भुरादित्यः पुष्कराक्षो महास्वनः अनाधिनिधनो दाता विधाता धातृत्तमः अप्रमेयो ऋषिकेशो वर्मनाभो वरप्रभुः विश्वकर्मा मनस्पष्टास्तविष्टस्तविरोर्ध्रुवः अर्काह्यश्चाश्वतकृष्णो लोहिताक्षप्रदर्शनः प्रभूतस्त्रिकगुप्धाम पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्शकृतज्ञकृतिरात्मवान् सुरेशः शरणं शर्मा विश्वनेता प्रजाभवः अहः संवत्सरो व्यालप्रत्ययः सर्वदर्शनः अयः सर्वेश्वरः सिद्ध्यः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेजात्मा सर्वयोगविनिष्पृतः वसुर्वसुमनाससद्यः समात्मा संवितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरावभ्रुर्विश्वयोनिस्तुतिष्टवाः अमृतश्चात्मदस्तानुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षस्तुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंष्ट्रश्चतुर्भुजः प्रातिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनर्गो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रां सुरमोघस्तुचिरोर्जितः अजीन्द्रसङ्ग्रहः सर्गो धृतात्मा निजमोजमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अजीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य बभुः श्रीमानमेयात्मा महाधृतृत् महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धस्तुरानन्दो गोविन्दो गोविदात्पतिः मरीचिर्दमनोहंसः सुवर्णो भुजगोत्तमः हिरण्यनाभस्तुतवा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् शिरः अजो दुर्मर्शनश्चास्ता विसृतात्मा सुरारिः गुरुर्गुरुतमो तामः सत्यः सत्यपराक्रमः निमिषो निमिषस्वग्रीवाचस्पतिरुदारदीः अग्रणीर्गामने श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपाद आवर्तनो निवृत्तात्मा सम्प्रतः सम्प्रमर्दनः अहः संवर्तनो वह्निरनलो धरणीधरः सुप्रसादप्रसन्नात्मा विश्वभुक् विभुः सत्कर्ता सत्प्रहस्तादुरजह्नन्नारायणो नरः
असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छिभिः सिद्धार्थसिद्धसङ्कल्पसिद्धिरसिद्धिदाजनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्चाभिविक्तस्मृतिसाधनः सुभजोदर्धनो आग्नि महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपस्य शिविष्टप्रकाशनः ओजस्तेजोद्युतिधरप्रकाशात्मा प्रतापनः रघुधस्पष्टाक्षरो मन्त्रश्चन्द्रान्तर्भास्करद्युतिः अमृतांशोद्भवो बाणस्य बिन्दुस्सुरेश्वरः औषधं जगदस्येतुः सत्यधर्मपराक्रमः भूतभौजभवन्नाथः पवनः पावनो नलः कामः कामकृत्कार्तः कामः कामप्रदप्रभुः युगालिकृत्यावर्तो नैकमायो महाजनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्दजित इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुतो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रदिदप्राणप्राणदो बाधवानुजः अवानिधिरधिष्ठानमप्रमद्दप्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहत्मानुरादिदेवः पुरन्दरः अशोकस्तारणस्तानः सूरः सौरिर्जनेश्वरः अनुकूलस्य दावर्तः पद्मे पद्मनिवेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरवृत महर्षिरुद्धो वृत्तात्मा महाक्षो गरुडध्वजः अतुलस्य नभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समिरञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानविताशनः बुद्धवक्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणघटता विघटता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदोर्ध्रुवः परर्धिः परमस्पुष्टः पुष्टः पुष्टसुवेक्षणः रामो विरामो विरतो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्रणवप्रुदुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुसुदर्शनः कालः परमेष्टिपरिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तानप्रमाणं भीजमौजयो अर्थो नर्तो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूधर्मजूपो महामकः नक्षत्रणेमिर्नक्षत्री क्षमः क्षामः समीरणः यज्ञ इत्यो महेद्यश्च क्रतुः सत्रं तदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुबोधः सुहृद मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापनस्ववसो व्यापी नैकात्मा नैककर्मकृत वत्सलो वत्सलो वत्सीरत्नगर्भोदनेश्वरः धर्मकृद्धर्मकृद्धर्मी सतसक्षरमक्षरो अविज्ञाता सहस्रान्तर्विदाता कृतलक्षणः गवस्तिनेव सपदसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देववृद्गुरुः उत्तनो गोपदीर्घोक्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमभोवृतः सोमः पुरजित्पुरसत्तमः विनयोजयः सत्यसन्तो दाधारः स्यात्मदां पतिः जीवो विनिहिता साक्षी मुकुन्दो मितविक्रमः अम्बोनिधिरदन्तात्मा महोदधिशयोऽन्तकः अजो महनः स्वाभाव्योजिता मित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मात्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपुरस्थितसाध्यक्षो महाशृङ्गकृतान्तकृत महावराहो गोविन्दः सुसेनः कनकाङ्गदी गुप्तो कपीरो गहनो गुप्तश्चक्रगदाधरः वेदास्माङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् मगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुरधारिणो द्रविणप्रदः द्विविस्पृक्सर्वधृव्यासो वाचस्पतियो निजः त्रिसामासामगस्साम निर्वाणं वेषजं विजक संज्ञातवृत्तमशान्तो निष्ठा शान्तिः पराजनो सुभाङ्गशान्तिधस्पृष्टा कुमलः कुमलेशजः
गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमवृत्शिवः श्रीवत्सवक्षा श्रीवास श्रीमति श्रीमताम्बरः श्रीधर श्रीधर श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमाल्लोकत्रयाश्रयः स्वक्षस्पङ्गजनानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा संकीर्तिश्चिन्न संशयः उदीर्णः सर्वदक्षक्षुरणीशस्याश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकस्तोकनाशनः अर्चिस्मानच्युतकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिनद प्रद्युम्नो मितविक्रमः कालनेमिह महावीरः सूरः सौरिर्जनेश्वरः त्रिलोकात्मा त्रिलोकेश केशभक्तेशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्ञा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रौ स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यपुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुर्वसुवनाथदेवो वसुर्वसुमुना हविः वसुगतिः सत्रुतिस्तत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निभासस्तु यामुनः भूतावासो वासुदेवः सर्वावसुनयो नलः दर्पः दर्पदो दुर्धो दुर्धरो तापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तस्य मूर्तिश्च दाननः एको नैकस्तवः कङ्किर्यत्त्वत्पदममुत्तमो लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्को पराङ्कश्चङ्कनाङ्कदी वीरः विषमस्सून्यो घृतासीरतरच्छलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधदोदन्यः सत्यमेधादरादरः तेजो वृचो द्रुधिरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपाद समावर्तो निवृत्तात्मा दुर्धयोधरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुराभासो दुरारिः शुभाङ्गो लोकसारङ्गस्तुतन्तुः सन्तवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभस्तुलोचनः अर्को वाचसनशृङ्गी जयन्तः सर्वविद्यते सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदर्कुन्दरकुन्दपर्जन्यः पावनो निलः अमृतांशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुहृदस्सिद्धस्य धृजच्चतुरापनः न्यग्रोधोदुम्बरोश्वस्तश्चानूरान्द्रविशूदनः सहस्रार्चिः सप्तजिह्वा सप्तैला सप्तवाहनः अमूर्तिरणगोचिन्त्यो भयकृत्वजनाशनः अनृहृतकृतस्थूलो गुणवर्णिर्गुणो महान् अधृतस्वधृतस्वास्य प्राक्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमस्कवनक्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वतः नियन्ता नियमो यमः सत्यवान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियारोहः प्रियकृत्प्रीतिवर्धनः विहाय जगतिर्ज्योतिर्सुरधिर्भुवमुक्तिमुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तौहदमुद्भोक्ता सुखदो नैकदोऽग्रजः अनिर्विण्णः सदा महर्षि लोकाधिष्ठानमद्भुतः सनातनातमतमः कविरः कविरौजयः स्वस्ति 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 दक्षिणः अनोद्रकुण्डलीचक्रे विक्रम ज्योतिदशाजनः शब्दादिगश्शब्दतः शिशिरः सर्वलेकरः अक्रूरप्येषलो रक्षो दक्षिणाक्षमिनाम्बरः विद्मत्तमो मे कवयः पुण्यश्रवणकीर्तनः उद्धारणो दुष्कृतिः पुञ्जो दुष्पप्रणाशनः वीरः नक्रः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमञ्जुर्भजावहः चतुरश्लोकवीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारणयोधाता पुष्पहासप्रजाकरः
ऊर्ध्वगस्तत्पदाधार प्राणद प्रणव प्रणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्मवृत्तिरादिकः भूर्भुवस्वस्तदस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञा यज्ञाङ्गो यज्ञवाहनः यज्ञवृद्यज्ञवृद्यज्ञी यज्ञवृद्यज्ञसाधनः यज्ञान्तकृद्यज्ञमुच्यमन्नमन्नादयेव च आत्मयोनिस्मजञ्जातो वैखानः सामगायनः देवकीनन्दनस्वश्चाक्षितीशः पावनाशनः शङ्खवृन्नन्दकीचक्रीशाङ्गधन्वागदाधरः तदाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणकीचक्रीशाङ्गधन्वागदाधरः तदाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः श्रीसर्वप्रहरणायुध ॐ नमः इति वनमालीगधीशाङ्गी शङ्की चक्रीचनन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतो वनमालीगधीशाङ्गी शङ्की चक्रीचनन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतो श्रीवासुदेवोऽभिरक्षतो ॐ नमः इति कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रदिव्यानामशेषेण प्रकीर्तिनो यैदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् स्तोमप्रेहतमानवः वेदान्तको ब्राह्मणस्याक्षत्रियो विजयी भवेत् वैश्योधनसमुद्रश्चात् शूद्रसुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चाप्नुयाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाः भक्तिमान् यः सदोत्ताय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं ध्यातिप्राधान्यमेव च अधराक्षयमाप्नोति श्रेयः प्राप्नोत्यनुत्तमो न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगात् त्वमुच्यते रोगात् हन्तो मुच्येत वन्दनात् भजान्मुच्येत वेदस्तो मुच्येदापन्न आपदः दुर्गान्यतिरत्याच पुरुषः पुरुषोत्तमो स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवास्त्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनो न वासुदेव भक्तानामशुभं विद्यते क्वचित् जन्ममृत्युजराव्याधि भयं नैवोपजायते इमं स्तममधीयान श्रद्धा भक्तिसमन्वितः युज्येतात्मा सुभक्षाद्यश्रीधृतिस्मृतिकीर्तिभिः न क्रोधोदन मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे ज्यौष्टचन्द्रार्कनक्षत्रं खञ्जिषो भूर्महोदधिः वासुदेवस्य वीर्येण विष्टानि महात्मनः ससुरासुरगन्धर्वं सयक्षो रसराक्षसो जयध्वदेवर्तदेजं कृष्णस्य रसराजनो इन्द्रियाणि मनोबुद्धिस्तत्त्वं तेजोबलं निधिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञयेव च सर्वागमानामाचारप्रथमं परिकल्पितः आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषजयतयो देवा महाभूतानि दातवः जङ्गमां जङ्गमं चेदं जगन्नारायणोद्भवो योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकतः त्रील्लोकान् व्याप्य भूतात्मा भुक्ते विश्वभगौ यजः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितो पठेत्यैच्छेत् पुरुषश्रेयः प्राप्नुं सुखायिता विश्वेश्वरमजं देवं जगतप्रभुमं यजो भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवो न ते यान्ति पराभवो नमः इति अर्जुनोवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भवजनार्दना श्रीभगवानुवाच यो मां नाम सहस्रेण श्रोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुतयेव न संशयः स्तुतयेव न संशय ॐ नमः इति व्यास उवाच वासनान् वासुदेवस्य वासितं ते जगन्नियो सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ते ॐ नमः इति पार्वत्युवाच केन मायेन लघुना विष्णोर्नाम सहस्रको पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वरोवाच
सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने श्रीराम नामवरानन ओं नमः इति ब्रह्म उवाच नमोऽस्मदन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोर्वाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः श्रीसहस्रकोटियुगधारिणे ओं नमः इति सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीरजयो भूतिर्ध्रुवा नीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यः परित्राणाय साधूनां विनाशाय च दुष्कृता धर्मसंस्थापनार्थाय सम्भवामि युगे युगे आर्ताविषण्णाश्चितिलाश्च वीताः घोरेषु युयादिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति आर्ताविषण्णाश्चितिलाश्च वीताः घोरेषु युयादिषु वर्तमानाः संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा निरुद्धे स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा निरुद्धे स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायणि नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चानि विक्तानि क्षमस्व पुरुषोत्तम आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय